गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां వందే గురుపరంపరాం. ముందుగా సంకల్పం చెప్పుకొని గణపతి పూజ చేసి తర్వాత అమ్మవారికి పూజ ప్రారంభించాలి. ధ్యానం. పుస్తకే తు యతో దేవి క్రీడతే పరమార్థతః తతస్తత్ర ప్రకుర్వీత ధ్యానమావాహనాదికం. ధ్యానమేవం ప్రకుర్వీత సాధనో విజితేంద్రియః ప్రణవాసనమారూఢం తదర్థత్వేన నిశ్చితాం. అంకుశం చాక్షసూత్రం చ పాశం వీణాం చ ధారిణీం ముక్తాహారసమాయుక్తం మోదరూపాం మనోహరం. ఓం సరస్వత్యై నమః. ధ్యాయామి. ఆవాహనం. అత్రాగచ్చ జగద్వంద్యే సర్వలోకైకపూజితే మయా కృతమిమాం పూజాం గృహాణ జగదీశ్వరీ. ఓం సరస్వత్యై నమః. ఆవాహయామి. ఆసనం. అనేకరత్న సంయుక్తం సువర్ణేన విరాజితం ముక్తామణియుతం చారుచాసనం తే దదామ్యహం. ఓం సరస్వత్యై నమః. ఆసనం సమర్పయామి. పాద్యం. గంధపుష్పాక్షతైః సార్ధం శుద్ధతోయేన సంయుతం శుద్ధస్ఫటికతుల్యాంగీ పాద్యం తే ప్రతిగృహ్యతాం. ఓం సరస్వత్యై నమః. పాదయోః పాద్యం సమర్పయామి. అర్ఘ్యం. భక్తాభీష్టప్రదే దేవీ దేవదేవాదివందితే ధాతృప్రియే జగద్ధాత్రీ దదామ్యర్ఘ్యం గృహాణ మే. ఓం సరస్వత్యై నమః. హస్తయోః అర్ఘ్యం సమర్పయామి. ఆచమనీయం. పూర్ణచంద్రసమానాభే కోటిసూర్యసమప్రభే భక్త్యా సమర్పితం వాణి గృహాణాచమనీయకం. ఓం సరస్వత్యై నమః. ఆచమనీయం సమర్పయామి. మధుపర్కం. కమలభువనజాయే కోటిసూర్యప్రకాశే విశదశుచివిలాసే కోమలే హారయుక్తే దధిమధుఘృతయుక్తం క్షీరరంభాఫలాఢ్యం సురుచిరమధుపర్కం గృహ్యతాం దేవవంద్యే. ఓం సరస్వత్యై నమః. మధుపర్కం సమర్పయామి. పంచామృతస్నానం. దధిక్షీరఘృతోపేతం శర్కరామధుసంయుతం పంచామృతస్నానమిదం స్వీకురుష్వ మహేశ్వరీ. ఓం సరస్వత్యై నమః. పంచామృతస్నానం సమర్పయామి. శుద్ధోదకస్నానం. శుద్ధోదకేన సుస్నానం కర్తవ్యం విధిపూర్వకం సువర్ణకలశానీతైః నానాగంధసువాసితైః. ఓం సరస్వత్యై నమః. శుద్ధోదకస్నానం సమర్పయామి. వస్త్రయుగ్మం. శుక్లవస్త్రద్వయం దేవీ కోమలం కుటిలాలకే మయి ప్రీత్యా త్వయా వాణి బ్రహ్మాణి ప్రతిగృహ్యతాం. ఓం సరస్వత్యై నమః. వస్త్రయుగ్మం సమర్పయామి. యజ్ఞోపవీతం. శబ్దబ్రహ్మాత్మికే దేవీ శబ్దశాస్త్రకృతాలయే బ్రహ్మసూత్రం గృహాణత్వం బ్రహ్మశక్రాదిపూజితే. ఓం సరస్వత్యై నమః. యజ్ఞోపవీతం సమర్పయామి. ఆభరణాని. కటకమకుటహారైః నూపురైః అంగదాన్యైః వివిధసుమణియుక్తైః మేఖలారత్నహారైః కమలదళవిలసే కామదే సంగృహీష్వ ప్రకటితకరుణార్ద్రే భూషితే భూషణాని. ఓం సరస్వత్యై నమః. ఆభరణాని సమర్పయామి. గంధం. చందనాగరుకస్తూరీ కర్పూరాద్యైశ్చ సంయుతం గంధం గృహాణ త్వం దేవీ విధిపత్ని నమోస్తుతే. ఓం సరస్వత్యై నమః. గంధం సమర్పయామి. అక్షతాన్.
हरिद्राकुङ्कुमोपेतान् अक्षतान् स्यालिसम्भवान् मया दत्ताननेकांश्च स्वीकुरुष्व महेश्वरी। ॐ सरस्वत्यै नमः। अक्षतान् समर्पयामि। पुष्पाणि मन्दारादिषु पुष्पैश्च मल्लिकाभिर्मनोहरैः करवीरैः मनोरम्यैः वकुलैः केतकैः शुभैः पुन्नगैर्जातिकुसुमैः मन्दारैश्च सुशोभितैः कल्पितानि च माल्यानि गृहाणामरवन्दिते। ॐ सरस्वत्यै नमः। पुष्पैः पूजयामि। अथ अङ्गपूजा। ॐ ब्रह्मण्यै नमः। पादौ पूजयामि। ॐ भारत्यै नमः। गुल्फौ पूजयामि। ॐ जगत्स्वरूपिण्यै नमः। जङ्घौ पूजयामि। ॐ जगदाद्यायै नमः। जानुनी पूजयामि। ॐ चारुविलासिन्यै नमः। ऊरू पूजयामि। ॐ कमलभूमये नमः। कटिं पूजयामि। ॐ जन्महीनायै नमः। जघनं पूजयामि। ॐ गम्भीरनाभये नमः। नाभिं पूजयामि। ॐ हरिपूज्यायै नमः। उदरं पूजयामि। ॐ लोकमात्रे नमः। स्तनौ पूजयामि। ॐ विशालवक्षसे नमः। वक्षस्थलं पूजयामि। ॐ गानविचक्षणायै नमः। कण्ठं पूजयामि। ॐ स्कन्दप्रपूज्यायै नमः। स्कन्दान् पूजयामि। ॐ घनबाहवे नमः। बाहून् पूजयामि। ॐ पुस्तकधारिण्यै नमः। हस्तान् पूजयामि। ॐ श्रोत्रियबन्धवे नमः। श्रोत्रे पूजयामि। ॐ वेदस्वरूपायै नमः। वक्त्रं पूजयामि। ॐ सुवासिन्यै नमः। नासिकां पूजयामि। ॐ बिम्बसमानोष्ठ्यै नमः। ओष्ठौ पूजयामि। ॐ कमलचक्षुषे नमः। नेत्रे पूजयामि। ॐ तिलकधारिण्यै नमः। फालं पूजयामि। ॐ चन्द्रमूर्तये नमः। चिकुरं पूजयामि। ॐ सर्वप्रदायै नमः। मुखं पूजयामि। ॐ सरस्वत्यै नमः। शिरः पूजयामि। ॐ ब्रह्मरूपिण्यै नमः। सर्वाण्यङ्गानि पूजयामि। अथ सरस्वती अष्टोत्तरशतनामावलिः। श्री सरस्वती अष्टोत्तरशतनामावली। ॐ सरस्वत्यै नमः। ॐ महाभद्रायै नमः। ॐ महामायायै नमः। ॐ वरप्रदायै नमः। ॐ श्रीप्रदायै नमः। ॐ पद्मनिलयायै नमः। ॐ पद्माक्ष्यै नमः। ॐ पद्मवक्त्रकायै नमः। ॐ शिवानुजायै नमः। ॐ पुस्तकभृते नमः। ॐ ज्ञानमुद्रायै नमः। ॐ रमायै नमः। ॐ परायै नमः। ॐ कामरूपायै नमः। ॐ महाविद्यायै नमः। ॐ महापातकनाशिन्यै नमः। ॐ महाश्रयायै नमः। ॐ मालिन्यै नमः। ॐ महाभोगायै नमः। ॐ महाभुजायै नमः। ॐ महाभागायै नमः। ॐ महोत्साहायै नमः। ॐ दिव्याङ्गायै नमः। ॐ सुरवन्दितायै नमः। ॐ महाकाल्यै नमः। ॐ महापाशायै नमः। ॐ महाकारायै नमः। ॐ महाङ्कुशायै नमः। ॐ पीतायै नमः। ॐ विमलायै नमः। ॐ विश्वायै नमः। ॐ विद्युन्मालायै नमः। ॐ वैष्णव्यै नमः। ॐ चन्द्रिकायै नमः। ॐ चन्द्रवदनायै नमः। ॐ चन्द्रलेखाविभूषितायै नमः। ॐ सावित्र्यै नमः। ॐ सुरसायै नमः। ॐ देव्यै नमः। ॐ दिव्यालङ्कारभूषितायै नमः। ॐ वाग्देव्यै नमः। ॐ वसुदायै नमः। ॐ तीव्रायै नमः। ॐ महाभद्रायै नमः। ॐ महाबलायै नमः। ॐ भोगदायै नमः। ॐ भारत्यै नमः। ॐ भामायै नमः।
ॐ गोविन्दायै नमः। ॐ गोमत्यै नमः। ॐ शिवायै नमः। ॐ जटिलायै नमः। ॐ विन्ध्यवासायै नमः। ॐ विन्ध्याचलविराजितायै नमः। ॐ चण्डिकायै नमः। ॐ वैष्णव्यै नमः। ॐ ब्राह्म्यै नमः। ॐ ब्रह्मज्ञानैकसाधनायै नमः। ॐ सौदामिन्यै नमः। ॐ सुधामूर्त्यै नमः। ॐ सुभद्रायै नमः। ॐ सुरपूजितायै नमः। ॐ सुवासिन्यै नमः। ॐ सुनासायै नमः। ॐ विनिद्रायै नमः। ॐ पद्मलोचनायै नमः। ॐ विद्यारूपायै नमः। ॐ विशालाक्ष्यै नमः। ॐ ब्रह्मजायायै नमः। ॐ महाफलायै नमः। ॐ त्रयीमूर्तये नमः। ॐ त्रिकालज्ञायै नमः। ॐ त्रिगुणायै नमः। ॐ शास्त्ररूपिण्यै नमः। ॐ शुम्भासुरप्रमथिन्यै नमः। ॐ सुभदायै नमः। ॐ सर्वात्मिकायै नमः। ॐ रक्तबीजनिहन्त्रै नमः। ॐ चामुण्डायै नमः। ॐ अम्बिकायै नमः। ॐ मुण्डकायप्रहरणायै नमः। ॐ धूम्रलोचनमर्दनायै नमः। ॐ सर्वदेवस्तुतायै नमः। ॐ सौम्यायै नमः। ॐ सुरासुरनमस्कृतायै नमः। ॐ कालरात्रै नमः। ॐ कलाधारायै नमः। ॐ रूपसौभाग्यदायिन्यै नमः। ॐ वाग्देव्यै नमः। ॐ वरारोहायै नमः। ॐ वाराह्यै नमः। ॐ वारिजासनायै नमः। ॐ चित्राम्बरायै नमः। ॐ चित्रगन्धायै नमः। ॐ चित्रमाल्यविभूषितायै नमः। ॐ कान्तायै नमः। ॐ कामप्रदायै नमः। ॐ वन्द्यायै नमः। ॐ विद्याधरसुपूजितायै नमः। ॐ श्वेताननायै नमः। ॐ नीलभुजायै नमः। ॐ चतुर्वर्गफलप्रदायै नमः। ॐ चतुराननसाम्राज्यायै नमः। ॐ रक्तमध्यायै नमः। ॐ निरञ्जनायै नमः। ॐ हंसासनायै नमः। ॐ नीलजङ्घायै नमः। ॐ ब्रह्मविष्णुशिवात्मिकायै नमः इति श्रीसरस्वती अष्टोत्तरशतनामावलिः। ॐ सरस्वत्यै नमः। नानाविधपरिमलपुष्पाणि समर्पयामि। धूपं दशाङ्गङ्गुलोपेतं सुगन्धं च मनोहरं। धूपं गृहाण कल्याणि वरदे प्रतिगृह्यताम्। ॐ सरस्वत्यै नमः। धूपमाघ्रापयामि। दीपं घृतत्रिवर्तिसंयुक्तं दीपितं दीपमम्बिके। गृहाण चित्स्वरूपे त्वं कमलासनवल्लभे। ॐ सरस्वत्यै नमः। दीपं दर्शयामि। धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि। नैवेद्यम् अपूपान् विविधान् स्वादून् शालिपिष्ठोपपाचितान् मृदुलान् गुडसम्मिश्रान् सज्जीरकमरीचिकान् कदलीपनसाम्राणि च पक्वानि सुफलानि च कन्दमूलव्यञ्जनानि सोपदंशं मनोहरम् अन्नं चतुर्विधोपेतं क्षीरान्नं च घृतं दधि भक्ष्यभोज्यसमायुक्त नैवेद्यं प्रतिगृह्यताम्। ॐ सरस्वत्यै नमः। नैवेद्यं समर्पयामि। ॐ भूर्भुवस्सुवः तत्सविदुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सत्यं त्वरितेन परिषिञ्चामि अमृतमस्तु अमृतोपस्तरणमसि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। मध्ये मध्ये पानीयं समर्पयामि। अमृतापिधानमसि उत्तरापोसनं समर्पयामि। हस्तौ प्रक्षालयामि। पादौ प्रक्षालयामि। शुद्ध आचमनीयं समर्पयामि।
ॐ सरस्वतीदेव्यै नमः। नैवेद्यं समर्पयामि। ताम्बूलं च सकर्पूरं पूगनागदलैर्युतं गृहाण देवदेवेसि तत्त्वरूपी नमोऽस्तु ते। ॐ सरस्वत्यै नमः। ताम्बूलं समर्पयामि। नीराजनं गृहाणत्वं जगदानन्ददायिनि जगत्तिमिरमार्ताण्डमण्डले ते नमो नमः। ॐ सरस्वत्यै नमः। नीराजनं समर्पयामि। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रान्विता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा पूजिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। शारदे लोकमातस्त्वम् आश्रिताभीष्टदायिनी पुष्पाञ्जलिं गृहाणत्वं मया भक्त्या समर्पितम्। ॐ सरस्वत्यै नमः। सुवर्णदिव्यमङ्गलमन्त्रपुष्पं समर्पयामि। प्रदक्षिणं पाशाङ्कुशधरावाणी वीणापुस्तकधारिणी मम वक्त्रे वसेन्नित्यं दुग्धकुन्देन्दुनिर्मला चतुर्दशसु रमते या सरस्वती चतुर्दशेषु लोकेषु सा मे वाचि वसेच्चिरं पाहि पाहि जगद्वन्द्ये नमस्ते भक्तवत्सले नमस्तुभ्यं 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 नमो नमः। ॐ सरस्वतीदेव्यै नमः। सप्रदक्षिणनमस्कारान् समर्पयामि। क्षमा प्रार्थना यस्य स्मृत्या च नामोक्त्या तपः पूजा क्रियादिषु न्यूनं सम्पूर्णतां याति सद्यो वन्दे तमच्युतम्। अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मां मत्वा क्षमस्व परमेश्वरी। मन्त्रहीनं क्रियाहीनं भक्तिहीनं महेश्वरी यत्पूजितं मया देवी परिपूर्णं तदस्तु ते। अनया ध्यान आवाहनादि षोडशोपचारपूजया भगवती सर्वात्मिका श्रीसरस्वती देवता सुप्रीता सुप्रसन्ना वरदा भवतु। मम इष्टकाम्यार्थसिद्धिरस्तु। श्रीसरस्वती द्वादशनामस्तोत्रम्। सरस्वतीमहं वन्दे वीणापुस्तकधारिणीं हंसवाहसमायुक्तां विद्यादानकरीं मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहिनी पञ्चमं जगति ख्याता षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तमष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्य प्रसन्ना परमेश्वरी सा मे वसतु जिह्वाग्रे ब्रह्मरूपा सरस्वती इति श्रीसरस्वती द्वादशनामस्तोत्रम्। शारदनीरदेन्दुघनसारपटीरमराळमल्लिकाहार तुषारफेनरजताचलकाशफणीश कुन्दमन्दारसुधापयोधिसिततामरसामरवाहिनी शुभाकारतनुप्पुनिन्नुमदिगानगयन्नडु कल्गुभारती सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा पद्मपत्रविशालाक्षि पद्मकेसरिवर्णनि नित्यं पद्मालयां देवी सा मां पातु सरस्वती सरस्वतीं सत्यवासां सुधां सुसमविग्रहां स्फटिकाक्षस्रजं पद्मं पुस्तकं च सुखं करैः चतुर्भिर्दधतीं देवीं चन्द्रबिम्बसमाननां वल्लभामखिलार्धानां वल्लकीवादनप्रीत्यां भरतीं भावये देवीं भाषाणामधिदेवतां भावितां हृदये सद्भिः भामिनीं परमेष्ठिनः
चतुर्भुजां चन्द्रवर्णां चतुराननवल्लभाम् आराधयामि वाणीं ताम् आश्रितार्थप्रदायिनीम् कुन्दप्रसूनरदनां मन्दस्मितसुभाननां गन्धर्वपूजितां वन्दे नीरजासनवल्लभां या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रान्विता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा पूजिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे मृडत्वं च हरेर्देवी त्राहि मां शरणागतम् इति श्रीसरस्वतीस्तोत्रम्। ॐ श्रीसरस्वतीदेव्यै नमः। प्रसादं शिरसा गृह्णामि। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवि नारायणि नमोऽस्तु ते। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। स्वस्ति प्रजाभ्य परिपालयन्तां न्यायेन मार्गेण महीं महीषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। सर्वे जनाः सुखिनो भवन्तु। समस्तसन्मङ्गलानि सन्तु। ॐ शान्तिः शान्तिः शान्तिः।